श्रीमहालक्ष्मीस्तोत्रं सुत उवाचा लक्ष्मी श्रीकमला माता विष्णुप्रिया पद्मालया पद्महस्ता पद्माक्षी लोकसुन्दरी सती भूतानामीश्वरी नामीश्वरी नित्यं सत्या सर्वागता शिवा विष्णुपत्नी महादेवी क्षीरोदतनय रमा अनन्ता लोकमाता च भोर्लीला सुखप्रदा रुक्मिणी चक्तता सीता सर्वा वेदावती शुभा शची सरस्वती गौरी शान्ति स्वाहा सदारथिः नारायणी वरारोह विष्णो नित्योनपायिनी एतानि पुण्यनामानि प्रातरुत्थाय यः पठेत् ऐश्वर्यमतुलं प्रोक्तं धनधान्यमकल्मषम् इति श्रीविष्णुपुराणे सुतशौनकसंवादे श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णं यदक्षरपद्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी महालक्ष्मी नमोऽसुते ಈ ಶ್ಲೋಕ ನಿಮಗೆ ಇಷ್ಟ ಆದರೆ ಲೈಕ್ ಮಾಡಿ ಮತ್ತು ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು ಈ ಶ್ಲೋಕದ ಲಿರಿಕ್ಸ್ನ ನಾನು ಡಿಸ್ಕ್ರಿಪ್ಷನ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ಹಾಕಿದ್ದೀನಿ ನೋಡಿ ಓದ್ಕೊಳ್ಳಿ ಧನ್ಯವಾದಗಳು